नमो यम्याय च क्षम्याय च नमो श्रुत्याय च वसन्याय च नमो उर्वाय च खल्याय च नमो वर्ण्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमो सुसेनाय च सुरताय च नमः सुराचारवेदिने च नमो विल्मिने च कविचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो विष्णवे च परमपुरुषाय च नमो शम्भुने ईशुदेवते च नमो विष्णुने च आयुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्मिताय च पथ्याय च नमः पाठ्याय च नित्याय च नमः कुल्याय च सदस्याय च नमो नादयाय च वैसन्ताय च नमः गोप्याय च चावट्याय च नमो विद्याय च वातुप्याय च नमो विद्याय च विद्युताय च नमो वर्षाय च वर्षाय च नमो वाक्याय च विस्मयाय च